गणेशदिव्यदुर्गस्तोत्रं श्रीकृष्णमुवाचा वद शिवमहानाथपार्वतीरमणीश्वरा दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वरा ईश्वर उवाचा शृणु कृष्ण प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् गणेशदुर्गदिव्यं चाशृनु वक्ष्यामि भक्तितः त्रिपुरवधवेलायां स्मरणीयं किमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः श्रीकृष्ण हे रम्बस्य दुर्गमिदं वदत्वं भक्तवत्सला ईश्वरमुवाचा शृणुवत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं सङ्ग्रामे च श्मशाने चारण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैवमुच्यते भयात् प्राच्यां रक्षतु हे रम्बहाग्नेयामग्नितेजसा याम्यां लम्बोदरो रक्षेत् नैरुत्यां पार्वतीसुतः ीच्यां वक्रतुण्डश्चावायव्यां प्रभुः गणेशः पातु औदीच्यां यीशान्यामीश्वरस्तथा ऊर्ध्वं रक्षेथुम्रवर्णो ह्यतस्तात्पापनाशिनः एवं दशदिशो रक्षेत् हीरम्भो विघ्ननाशनः हेरम्बस्य दुर्गमिदं त्रिकालं यः पटेन्नरः कोटिजन्म कृतं पापं एका वृत्तेन नश्यति मन्त्रितम् ललाटं चर्चितं येन मात्रागमसहस्राणि सुरापानशतानि च ते नस्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्ततुण्डस्या नरो भुङ्क्ते तु भक्तितः राजदानसहस्राणि तेषां फलमवाप्नुयात् कदाचित्पक्यते भक्त्या हिरम्भस्य प्रसादतः शाकिनी डाकिनी भूतप्रीता वेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणस्यन्ति च दूरतः भूर्जे वा ताडपत्रे वा दुर्गहैरम्बमालिखेत् करमूले द्रुतं येनाकरस्ताः सर्वसिद्धयः एकमावर्तनं भक्त्या पटे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात्फलम् इति श्रीपद्मपुराणे गणेशदिव्यदुर्घस्तोत्रं सम्पूर्णम्